आकीर्णे नखराजिकान्तिविभवैः उद्यत्सुधावैभवैः आधौ तेऽपि च पद्मरागललिते हंसव्रजैराश्रिते नित्यं भक्तिवधूगणैश्च रहसि स्वेच्छाविहारं कुरु। स्थित्वा मानसराजहंसगिरिजानाथाङ्घ्रिसौधान्तरे शम्भुध्यानवसन्तसङ्गिनि हृदरा मेघजीर्णच्छदाः ह्रस्ता भक्तिलताच्छटा विलसिताः पुण्यप्रवालश्रिताः दीप्यन्ते गुणकोरकाजपवचः पुष्पाणि सद्वासना ज्ञानानन्दसुधामरन्दलहरी संवित्फलाभ्युन्नतिः। नित्यानन्दरसालयं सुरमुनिस्वान्ताम्बुजाताश्रयम् स्वच्छं सद्विजसेवितं कलुषवृत्सद्वासनाविष्कृतम् शम्भुध्यानसरोवरं व्रजमनोहंसावतं सस्थिरम् किं क्षुद्राश्रयपल्वलभ्रमणसञ्जातश्रमं प्राप्स्यसि। आनन्दामृतपूरिता हरपदाम्भोजालवालोद्यता स्थैर्योपघ्नमुपेत्य भक्तिलतिका शाखोपशाखान्विता उच्चैर्मानसकायमानपटलीम् आक्रम्य निष्कल्मषा नित्याभीष्टफलप्रदा भवतु मे सत्कर्म संवर्धिता। सन्ध्यारम्भ विजृम्भितं श्रुतिशिर स्थानान्तराधिष्ठितं सप्रेम भ्रमराभिराममसकृत् सद्वासनाशोभितम् भोगीन्द्राभरणं समस्तसुमनः पूज्यं गुणाविष्कृतम् सेवे श्रीगिरिमल्लिकार्जुनमहालिङ्गं शिवालिङ्गितम्।